भवतः नाम किं? मम नाम आर्यन। भवत्याः नाम किं? मम नाम दक्षिता। अहं PP2 कक्षायां पठामि। मम शिक्षिकायाः नाम निसर्गमन्। मम समीपे 4 अङ्कन्यः सन्ति। अहं नर्सरी कक्षायां पठामि। मम शिक्षिकायाः नाम सौम्यानाम्। अहं प्रतिदिनं सायङ्काले क्रीडामि। अहं नर्सरी कक्षायां पठामि। मम शिक्षिकायाः नाम प्रतिदिनं अहं मातापितरौ नमामि। अहं PP1 कक्षायां पठामि। मम शिक्षिकायाः नाम नैनामम्। अहं प्रतिदिनं श्लोकान् वदामि। अहं नर्सरी कक्षायां पठामि। मम शिक्षिकायाः नाम दिव्यानाम्। अहं प्रतिदिनं संस्कृतं पठामि। अहं PP2 कक्षायां पठामि। मम शिक्षिकायाः नाम शुभाना। मम गृहस्य समीपे वाटिका अस्ति। अहं PP1 कक्षायां पठामि। मम शिक्षिकायाः नाम लावण्यमम्। मम पितामही मां रामायणकथां श्रावयति। अहं PP1 कक्षायां पठामि। मम शिक्षिकायाः नाम रञ्जितमम्। अहं रङ्गवल्लीं रचयामि। वयं सर्वे प्रबुद्धप्रतिष्ठानस्य छात्राः। अस्माकं शाला KR-पेटे जयनगरे अस्ति। तत्र वयं शयामः, लिखामः, गायामः, क्रीडामः। उत्तमछात्राः भवामः।